समवर्तता पदव्यां भूमेति समश्रोत्रात् तथा लोकन्न कल्पये सप्तस्यानपरिहितस्य स्त्रे सप्त समिदः कृत्वा देवा जदयज्ञतन्नानो अवधनपुरुषं वसो यज्ञेन यज्ञमययन्त देवा स्थानि धर्माणि प्रथमोऽन्यासा देहानकमहिमाना सचन्दजद्रवुर्वे साध्या सन्ति देवाः सन्ति देवाः साध्या सन्ति देवाः ॐ सहस्राख्यं सततारं मोषे विपावनं कृत्वां तेन त्वाम् अभिषिञ्चामि पावमानं पुनन्तु ते पावमानं पुनन्तु ते भवते वरुणो राजा भव सूर्य बृहस्पति भगमिन्द्रश्च लवताः भव सन्तोः हविर्भुजा पावमानसुवर्चेन पवित्रेण विचरपणा यो पोता सह तदामानं पुनातु मम सदास्तु मे पुनातु मम दिवं जन्ना पुनन्तो वसबोधिया विश्वदेव पुनीतमा जातो वेद पुनीः समा पावमानि स्वस्थायानि सुदगाहि कृतच्युचा रोषिभिः स्वम्भुषाः तोरसो ब्रह्मणे स्वमृतो हिता पावमानेः दिशन्तु नो इमं लोकाः अथो अमुकामा मर्मोदयन्तु नो देवि दिव्ये समाहिता ये तेन दिव्या पवित्रेण आत्मनं पुनते सदा तेन सहस्रधारेण आप्यमानं पुनन्तु माम् प्रजापत्यपवित्रो सतो हुत्यामा हिरण्यतो सोमा स्वस्तो वरिण समेध्या गोमापजा प्रणुवि पुनातो जातो वेदो ममर्यन्दाः पुनातु नो जनमे गर्भवसतो पापमुग्रत जायता मनस्य च किञ्जन्तीत्यता जातः सह जयीपि च वर्धोतो मे तपापमानः वीरः पुनामे गुर्दष्टं दुरते पापं यश्चाज्ञानं कृतं कृता अश्चाः चीताश्च संयज्ञ कदपापमानवीरं पुनः फोन करता तार मां नहीं है बा करने ये केड़े रद्दी जन कुछ ने देखो ओम दुर्दष्टं दुरितातीपां पापज च ज्ञानं कृते कृतम् अजाचतण्ड संजभ्योतप्लवमानि विरं पुनामि ओम पावमाने स्वस्तिजने जाविगच्छन्ति नन्ननं भुवनस्य भक्षयाः न भक्षयतं मृतदपा न गच्छति